ओम श्री परमात्मने नमः। अथ अष्टाविंशोऽध्यायः। अथातो विविधाशीतपीतीयम् अध्यायं व्याख्यास्यामः। इतिहस्माः भगवान् आत्रेयः। विविधम् अशितं पीतं लीढं खादितं जन्तोः हितम् अन्तरग्निसन्धुक्षितबलेन यथा स्वेन उष्मणा सम्यक् विपच्यमानं कालवदनवस्थित सर्वधातुपाकम् अनुपहत सर्वधातूष्म मारुतस्रोतः केवलं शरीरम् उपचय बलवर्णसुखायुषा योजयति शरीरधातून् ऊर्जयति च। धातवो हि धात्वाहाराः प्रकृतिम् अनुवर्तन्ते। तत्राहारप्रसादाख्यो रसः किट्टं च मलाख्यम् अभिनिवर्तते। किट्टात् स्वेद मूत्र पुरीश वातपित्तश्लेष्माणः कर्णाक्षिनासिकास्य लोमकूपप्रजननमलाः केश श्मश्रु लोम नखादयश्चावयवाः पुष्यन्ति त्वाहाररसाद्रसरुधिरमांसमेदोऽस्थिमज्जशुक्रौजांसि पंचेन्द्रियद्रव्याणि धातुप्रसादसंज्ञकानि शरीर सन्धिबन्धपिच्छादयश्चावयवाः ते सर्व एव धातवो मलाख्याः प्रसादाख्याश्च रसमलाभ्यां पुष्यन्तः स्वं मानम् अनुवर्तन्ते यथावयः शरीरम्। एवं रसमलौ स्वप्रमाणावस्थितावाश्रयस्य समधातोः धातुसाम्यम् अनुवर्तयतः निमित्ततस्तु क्षीणवृद्धानां प्रसादाख्यानं धातूनां वृद्धिक्षयाभ्याम् आहारमूलाभ्यां रसः साम्यम् उत्पादयति आरोग्याय। किट्टं च मलानाम् एवम् एव स्वमानातिरिक्ताः पुनः उत्सर्गिणः शीतोष्णपर्यायगुणैश्चोपचर्यमाणा मलाः शरीर धातुसाम्यकराः समुपलभ्यन्ते। तेषां तु मलप्रसादाख्यानां धातूनां स्रोतांस्ययन मुखानि तानि यथा विभागेन यथा स्वं धातून् आपूरयन्ति। एवम् इदं शरीरम् अशितपीतलीढ खादितप्रभवम् अशितपीतलीढखादितप्रभवांश्चास्मिन् शरीरे व्याधयो भवन्ति। हिताहितोपयोगविशेषास्त्वत्र शुभाशुभविशेषकरा भवन्तीति। एवं वादिनं भगवन्तम् आत्रेयम् अग्निवेश उवाच। दृश्यन्ते हि भगवन् हितसमाख्यातम् अपि आहारम् उपयुञ्जाना व्याधिमन्तश्चागदाश्च तथैवाहितसमाख्यातम्। एवं दुष्टे कथं हिताहितोपयोगविशेषात्मकं शुभाशुभविशेषम् उपलभामहे इति। तम उवाच भगवान् आत्रेयः। न हिताहारोपयोगिनाम् अग्निवेश तन्निमित्ता व्याधयो जायन्ते न च केवलं हिताहारोपयोगात् एव सर्वव्याधिभयम् अतिक्रान्तं भवति। सन्ति हि ऋतेऽप्यहिताहारोपयोगात् अन्या रोगप्रकृतयः। तद्यथा कालविपर्ययः प्रज्ञापराधः शब्दस्पर्शरूपरसगन्धाश्चासात्म्या इति ताश्च रोगप्रकृतयो रसान् सम्यक् उपयुञ्जानम् अपि
पुरुषम् अशुभेनोपपादयन्ति तस्मात् हिताहारोपयोगिनोऽपि दृश्यन्ते व्याधिमन्तः। अहिताहारोपयोगिनां पुनः कारणतो न सद्यो दोषवान् भवति अपचारः। न हि सर्वाणि अपथ्यानि तुल्यदोषाणि न च सर्वे दोषास्तुल्यबलाः न च सर्वाणि शरीराणि व्याधिक्षमत्वे समर्थानि भवन्ति। तदेव हि अपथ्यं देशकालसंयोगवीर्यप्रमाणातियोगात् भूयस्तरम् अपथ्यं सम्पद्यते। स एव दोषः संश्रेष्टयो निर्विरुद्धोपक्रमो गम्भीरानुगतश्चिरस्थितः प्राणायतनसमुत्थो मर्मोपघाती कष्टतमः क्षिप्रकारी तमश्च सम्पद्यते। शरीराणि च अतिस्थूलानि अतिकृशानि अभिष्ट अनिविष्ट मांसशोणितास्थीनि दुर्बलान्यसात्म्याहारोपचितानि अल्पाहाराणि अल्पसत्त्वानि च भवन्ति अव्याधिसहानि। विपरीतानि पुनः व्याधिसहानि। एभ्यश्चैवापथ्याहारदोष शरीरविशेषेभ्यो व्याधयो मृदवो दारुणाः क्षिप्रसमुत्थाश्चिरकारिणश्च भवन्ति। ते एव वातपित्तश्लेष्माणः स्थानविशेषे प्रकुपिता व्याधिविशेषान् अभिनिर्वर्तयन्ति अग्निवेश। तत्र रसादिषु स्थानेषु प्रकुपितानां दोषाणां यस्मिन् स्थाने ये ये व्याधयः सम्भवन्ति तान् यथावत् अनुव्याख्यास्यामः। श्रद्धाचारुचिश्चास्य वैरस्य मारसज्ञता रल्लासो गौरवं तन्द्रा सांगमर्दोज्वरस्तमः पाण्डुत्वं श्रोतसाम्रोधः क्लिब्यं साधः कृशाङ्गता नाशोऽग्नेर्यथा कालं वलयः पलितानि च रसप्रदोषजा रोगा वक्ष्यन्ते रक्तदोषजाः कुष्ठ विसर्पपीडका रक्तपित्तमसृग्धरः गुदमेढ्रास्यपाकश्च प्लीहा गुल्मोऽथ विद्रधीः नीलिका कामलाव्यङ्गः पिप्लवस्तिलकालकाः दद्रुश्चर्मदलं स्वित्रं पामाकोठाश्रमण्डलं रक्तप्रदोषाज्जायन्ते शृणुमांसप्रदोषजान् अधिमांसार्बुदं कीलं गलशालूकशुण्डिके पूति मांसालजीगण्ड गण्डमालोपजिह्विकाः विद्यान् मांसाश्रयान् मेदः संश्रयास्तु प्रचक्ष्महे निन्दितानि प्रमेहाणां पूर्वरूपाणि यानि च अध्यस्थिदन्तौ दन्तास्थि भेदशूलं विवर्णता केशलोमनखश्मश्रु दोषाश्चास्थि प्रदोषजाः ऋक्पर्वणां भ्रमो मूर्छा दर्शनं तमसस्तथा अरुषां स्थूलमूलानां पर्वजानां च दर्शनं मज्जप्रदोषात् शुक्रस्य दोषात् क्लिब्यमहर्षणं रोगी वा क्लिबमल्पायुर्विरूपं वा प्रजायते न चास्य जायते गर्भः पतति प्रस्रवत्यपि शुक्रं हि दुष्टं सापत्यं
सदारं बाधते नरम् इन्द्रियाणि समाश्रित्य प्रकृप्यन्ति यदा मलाः उपघातोपघाताभ्यां योजयन्तीन्द्रियाणि ते स्नायौ शिराकण्डराभ्यो दुष्टाः क्लिश्नन्ति मानवम् स्तम्भसङ्कोचखल्लीभिर्ग्रन्थि स्फुरणसुप्तिभिः मलानाश्रित्य कुपिता भेदशोषप्रदूषणम् दोषामलानां कुर्वन्ति सङ्गोत्सर्गावतीव च विविधादशितात् पीतात् अहितात् लीढखादितात् भवन्त्येते मनुष्याणां विकाराय उदाहृताः तेषामिच्छन्ननुत्पत्तिं सेवेत मतिमान् सदा हितान्येव शितादीनि न स्युत्सज्जास्तथा मयाः रसजानां विकाराणां सर्वं लङ्घनमौषधम् विदिशोणितिकेऽध्याये रक्तजानां विषज्जितम् मांसजानां तु संशुद्धिः शस्त्रक्षाराग्निकर्म च अष्टौ निन्दितिकेऽध्याये मेदोजानां चिकित्सितम् अस्त्याश्रयाणां व्याधीनां पञ्चकर्माणि भेषजम् बस्त्यः क्षीरसर्पीषी तिक्तकोपहितानि च मज्जशुक्रसमुत्थानाम् औषधं स्वादुतिक्तकम् अन्नं व्यवायव्यायामो शुद्धिः काले च मात्रया शान्तिरिन्द्रियजानां तु त्रिमर्मीये प्रवक्ष्यते स्नायुवादिजानां प्रशमो वक्ष्यते वातरोगिके नवे गान्धारणेऽध्याये चिकित्सा संग्रहः कृतः मलजानां विकाराणां सिद्धिश्चोक्ता क्वचित् क्वचित् व्यायामात् उष्मणस्तेक्ष्ण्यात् हितस्यानवचारणात् कोष्ठाच्छाखामलायान्ति द्रुतत्वान्मारुतस्य च तत्रस्थाश्च विलम्बन्ते कदाचिन्न समीरिताः नादेशकाले कुप्यन्ति भूयो हेतुप्रतीक्षिणः वृद्ध्याविष्यन्दनात् पाकात् स्रोतो मुखविशोधनात् शाखा मुक्त्वा मलाः कोष्ठं यान्ति वायोश्च निग्रहात् अजातानामनुत्पत्तो जातानां विनिवृत्तये रोगाणां यो विधिर्दृष्टः सुखार्थी तं समाचरेत् सुखार्था सर्वभूतानां मताः सर्वा प्रवृत्तयः ज्ञानाज्ञानविशेषात्तु मार्गामार्गप्रवृत्तयः हितम् एवानुरुध्यन्ते प्रपरीक्ष्य परीक्षकाः रजो मोह प्रेतात्मानः प्रियमेव तु लौकिकाः श्रुतं बुद्धिः स्मृतिर्दाक्ष्यं धृतिर्हितनिषेवणं वाग्विशुद्धिः समोधैर्यम् आश्रयन्ति परीक्षकम् लौकिकं नाश्रयन्त्येते गुणा मोहरजः श्रितं तन्मूला बहवो यन्ति रोगाः शारीरमानसाः प्रज्ञापराधाद्यहितान् अर्थान्
पञ्चनिषेवते सन्धारयति वेगांश्च सेवते साहसानि च तदात्मसुखसंज्ञेषु भावेष्वग्नोऽनुरज्यते रज्यते न तु विज्ञाता विज्ञानेयमलीकृते न रागान्नाप्यविज्ञानात् आहारान् उपयोजयेत् परीक्षाहितम् अस्नीया देहो यायारसम्भवः आहारस्य विधावष्टो विशेषा हेतुसंज्ञकाः शुभाशुभसमुत्पत्तौ तान् परीक्ष्य प्रयोजयेत् परिहार्याण्यपथ्यानि सदा परिहरन् नरः भवत्य नृणतां प्राप्तः साधूनाम् इह पण्डितः यत्तु रोगसमुत्थानम् अशक्यम् इह केनचित् परिहर्तुं न तत्प्राप्य शोचितव्यं मनीषिभिः। तत्र श्लोकाः आहारसम्भवं वस्तु रोगाश्चाहारसम्भवाः हिताहितविशेषाच्च विशेषः सुखदुःखयोः सहत्वे च दुःखानां देहसत्त्वयोः विशेषो रोगसङ्घाश्च धातुजाये पृथक् पृथक् तेषां चैव प्रशमनं कोष्ठात् शाखा उपेत्य च दोषा यथा प्रकुप्यन्ति शाखाभ्यः कोष्ठमेत्य च प्राज्ञाग्नयोर्विशेषश्च स्वस्थातुरहितं च यत् विविधाशितपीतीये तत्सर्वं सम्प्रकाशितम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते सूत्रस्थाने विविधाशितपीतीयो नामाष्टाविंशोऽध्यायः इति अन्नपानचतुष्कः इति श्री धन्वन्तरिरर्पणमस्तु।